राजोवाच ततः अस्माभिः पठनीयं खलु। अस्तु सत्यम्। आम् आम्। अस्तु इदानीं तत्र सावित्री आगत्य पितुः पार्श्वे स्थितवती अस्ति। तावत्पर्यन्तं वयं गतसप्ताहे पठितवन्तः। ततः अग्रे राजोवाच। राजा इत्युक्ते अत्र इदानीम् अश्वपतिः काम् उवाच स्वपुत्रीमेव इत्युक्ते सावित्रीम् उवाच। पुत्रीं सावित्रीम् इदानीम् अश्वपतिः वदति। पुत्रिप्रदानकालस्ते न च कश्चिद् वृणोति माम् स्वयमन्विच्छ भर्तारं गुणैः सदृशमात्मनः। अत्र इदानीम् एषः वदति पुत्री ते प्रदानकालः इत्युक्ते तत्र कन्यादानं करणीयम् इत्युक्ते भवत्याः विवाहः मया निर्वर्तनीयः, भवत्याः विवाहः मया करणीयः अस्ति। न च कश्चिद् वृणोति मां वृणोति इत्युक्ते मम समीपम् आगत्य कोऽपि न पृच्छति। वृणोति इत्युक्ते याचते इत्यर्थः। याचते, वरयति, वृणोति, अर्थयति इत्येवम् एतानि सर्वाण्यपि समानार्थकक्रियापदानि। इत्युक्ते कोऽपि आगत्य मां न पृच्छति इत्युक्ते कन्यार्थं मां कोऽपि आगत्य न पृच्छति। न च कश्चिद् वृणोति माम्। अतः भवत्या किं करणीयं? स्वयमन्विच्छ भर्तारं स्वयम् अन्विच्छ। अन्विच्छ इति तत्र अन्वेषणं करोतु इत्यर्थे अन्विच्छति इति। भर्तारं स्वयम् अन्विच्छ गुणैः सदृशमात्मनः। गुणैः आत्मनः सदृशं भर्तारम् अन्विच्छ इत्युक्ते यः गुणैः भवत्याः सदृशः स्यात् इत्युक्ते भवत्यां यादृशाः गुणाः सन्ति तादृशैः गुणैः युक्तः यः कोऽपि यदि स्यात् तर्हि तादृशं भवती स्वयमेव पश्यतु, स्वयमेव तादृशस्य अन्वेषणं करोतु इति। तत्र इच्छति इत्येव क्रियापदमत्र अन्विच्छ इत्यत्र इच्छति इत्येव मूलं क्रियापदं तत्र अनु इति उपसर्गः योजितः अन्विच्छति इति। तस्य अन्वेषणं करोति अथवा चिनोति इत्यर्थः भवति। अत्र लोट्लकारे मध्यमपुरुषे एकवचनरूपम् अस्ति। एवञ्च तादृशं भवती स्वयमेव चिनोतु, स्वयमेव भवती अन्विष्यतु इति पुत्रीं वदति। प्रार्थितः पुरुषो यश्च सनिवेद्यस्त्वया मम विमृश्याहं प्रदास्यामि वरयत्वं यथेप्सितम्। यः पुरुषः प्रार्थितः सः त्वया मम निवेद्यः अहं विमृश्य प्रदास्यामि वरयत्वं यथेप्सितम्। इत्युक्ते यः पुरुषः त्वया प्रार्थितः, यः पुरुषः त्वया प्रार्थितः इत्युक्ते यं पुरुषं त्वं प्रार्थयसे इत्युक्ते यं पुरुषं त्वम् इच्छसि सः त्वया मम निवेद्यः इत्युक्ते माम् आगत्य तस्य विषये भवती वदतु। इत्युक्ते भवती स्वयं वरान्वेषणं करोतु। यः कोऽपि भवत्या इष्टः चेत् भवती यं कमपि परिणेतुम् इच्छति चेत् तादृशः कश्चित् लभ्यते चेत् इत्युक्ते गुणैः त्वया सदृशः कश्चित् लभ्यते चेत् भवती आगत्य मां निवेदयतु इत्युक्ते तस्य विषये मां वदतु। अहं विमृश्य भवतीं तस्मै प्रदास्यामि। तं यथेप्सितं त्वं तत्र वरयत्वं यथेप्सितम् इत्युक्ते भवत्याः इच्छानुसारं भवती इदानीम् अन्वेषणं करोतु। वरयति इत्युक्ते तत्र वरयति इति शब्दस्य इच्छति इत्यर्थः। अत्र तु भवती स्वयमेव इदानीं
भवत्याः इच्छानुगुणं यादृशः अपेक्षितः भवत्याः तादृशं भवती स्वयं पश्यतु इति पुत्रीं वदति। अनन्तरं वदति श्रुतं हि धर्मशास्त्रेषु पठ्यमानं द्विजातिभिः तथा त्वमपि कल्याणी गदतोमेव च शृणु। मया धर्मशास्त्रेषु द्विजातिभिः पठ्यमानं मया श्रुतं। द्विजातयः इत्युक्ते अत्र ब्राह्मणाः। द्विजातिभिः तन्नाम ब्राह्मणैः धर्मशास्त्रेषु पठ्यमानं। धर्मशास्त्रेषु पठ्यमानम् इत्युक्ते धर्मशास्त्रेषु तैः उक्तान् विषयान् अहं श्रुतवान् अस्मि। ते विषयाः मया श्रुताः। धर्मशास्त्रेषु ब्राह्मणाः किं किम् उक्तवन्तः अथवा किं वदन्ति, तत्र धर्मशास्त्रकाराः किं वदन्ति इत्येतत् मया श्रुतं। तथा त्वमपि कल्याणि गदतो मे वच शृणु। तथा इत्युक्ते तदनुसारम् अहं किञ्चित् वक्तुमिच्छामि, अतः मम तद्वचः त्वं शृणु इत्युक्ते मम तानि वाक्यानि भवती शृणोतु। गदतः मम इत्युक्ते धर्मशास्त्रानुगुणं गदतः इत्युक्ते वदतः मम। गदति इत्यस्य वदति इत्येव अर्थः। धर्मशास्त्रानुगुणं वदतः मम एतानि वचनानि अथवा एतद्वचः भवती शृणोतु इति वदति। अप्रदाता पिता वाच्यो वाच्यश्च अनुपश्यन् पतिः। तत्र किञ्चित् छन्दसः क्लेशः भवति, चिन्ता नास्ति। वाच्यश्चानु क्षम्यतां, तत्र पश्यन् इति न, अनुपयन् इति। वाच्यश्चानुपयन् पतिः मृते भर्तरि पुत्रश्च वाच्यो मातुररक्षिता। तत्र वाच्यः इति शब्दस्य आक्षेपणीयः अथवा निन्दनीयः इत्यर्थः। इत्युक्ते ये अत्र केचन अंशाः उक्ताः, एतान् अंशान् वयं येषु पश्यामः ते निन्दनीयाः भवन्ति। इत्युक्ते अत्र उक्तानि कार्याणि ये कुर्वन्ति ते निन्दनीयाः भवन्ति। ते के इत्युक्ते अप्रदाता पिता इत्युक्ते विवाहयोग्ये काले कन्यायाः प्रदानं, योग्याय वराय कन्यायाः प्रदानं यः पिता न करोति सः पिता वाच्यः भवति, इत्युक्ते निन्दनीयः भवति। अत्र सर्वत्रापि वाच्यः इति शब्दस्य निन्दनीयः इत्यर्थः। क्रियापदं तु तदेव, वक्ति इति यत् क्रियापदमस्ति प्रसिद्धं तदेव, किन्तु अत्र वाच्यः इति शब्दस्य महाभारते बहुत्र आगच्छति। सः वाच्यः भवति इत्युक्ते सः निन्दनीयः भवति इति। एवञ्च अप्रदाता पिता वाच्यः, यः पिता कन्यां विवाहयोग्ये काले योग्याय वराय न प्रददाति सः पिता वाच्यः भवति। तादृशः पिता वाच्यः भवति, निन्दनीयः भवति। तथैव वाच्यश्च अनुपयन् पतिः। तत्र यः पतिः न उपैति, उपैति इति शब्दस्य तत्र ऋतुकाले सङ्गमं न करोति, ऋतुकाले पत्न्याः सङ्गमं न करोति, यः तथा न करोति तादृशः पतिः वाच्यः, तादृशः पतिः निन्दनीयः। इत्युक्ते अत्र कीदृशः पिता निन्दनीयः, कीदृशः पतिः निन्दनीयः, कीदृशः पुत्रः निन्दनीयः इत्येवं ते त्रिविधाः अपि अत्र उच्यन्ते। अतः अत्र इदानीं पत्युः विषये उच्यते यः पतिः न उपैति, इत्युक्ते तत्र उपैति इति क्रियापदस्य अत्र विशेषार्थः एषः एव।
ऋतुकाले पत्न्याः सङ्गमं करोति इत्यर्थः उपैति इति। वस्तुतः उपैति इति शब्दस्य समीपं गच्छति इति अर्थः। तत्र एति इति क्रियापदम्, एति इतः यन्ति इति एतत् क्रियापदमस्ति। अत्र उप इति उपसर्गः। तत्र उप इति उपसर्गस्य योजनं यत्र यत्र भवति तत्र प्रायेण समीपम् इत्यर्थे तस्य प्रयोगः भवति। अतः उपैति इति शब्दस्य समीपं गच्छति इत्यर्थः। तर्हि अत्र उपैति इति शब्दस्य अर्थः समीपं गच्छति इत्युक्ते पत्न्याः सङ्गमं करोति इति। तर्हि अनुपयन् इति अत्र प्रयोगः कृतः। तत्र उपयन् इति शत्रुप्रत्ययान्तम्, उपैति इति शब्दस्य उपयन् इति शत्रुप्रत्ययान्तम्। अनुपयन् इत्युक्ते यः न उपैति सः, यः उपयन् न भवति सः अनुपयन् इत्युक्ते ऋतुकाले पत्न्याः सङ्गमं यः न करोति सः पतिः वाच्यः भवति, तादृशः पतिः निन्दनीयः भवति। तथैव कीदृशः पुत्रः निन्दनीयः भवति इति चेत् मृते भर्तरि मातुः अरक्षिता पुत्रश्च वाच्यः। भर्तरि मृते सति यदा पतिः मृतः भवति तदानीं तां स्त्रियम् अथवा तां महिलां कः पश्येत्, कः रक्षेत्? पुत्रः रक्षेत्। इत्युक्ते तादृशीं मातरं पुत्रः रक्षेत्। किन्तु यः पुत्रः तादृश्याः मातुः इत्युक्ते यस्याः भर्ता दिवङ्गतः इत्युक्ते स्वस्य पिता यदा दिवङ्गतः तदानीं मातुः रक्षणं यः न करोति तादृशः पुत्रः अपि वाच्यः, निन्दनीयः इत्येवं त्रयाणामपि विषये अत्र वदति। इत्युक्ते धर्मशास्त्रे धर्मशास्त्रकाराः एवं वदन्ति इति अश्वपतिः स्वपुत्रीं वदति। इदानीं विवाहयोग्ये काले योग्याय वराय कन्यां यः पिता न प्रददाति तादृशः पिता निन्दनीयः भवति। तथैव ऋतुकाले यः पत्न्याः सङ्गमं न करोति तादृशः पतिः अपि निन्दनीयः भवति। यदा भर्ता दिवङ्गतः भवति, भर्ता यदा म्रियते तदा यः पुत्रः मातरं न पश्यति तादृशः पुत्रः अपि, यः पुत्रः मातरं न रक्षति, मातुः तत्र पालनं न करोति, तादृशः पुत्रः अपि निन्दनीयः भवति। इत्युक्ते इदानीम् एतत् किमर्थं सः वदति? इदानीं भवती विवाहयोग्या अस्ति इत्युक्ते तत्र भवत्याः एषः इदानीं विवाहकालः इति कारणेन मया कस्मैचित् योग्याय वराय भवती प्रदातव्या, तत्कार्यमहं न करोमि चेत् अहं निन्दनीयः भवामि इति अत्र तात्पर्यम्। अनन्तरम् इदं मे वचनं श्रुत्वा भर्तुरन्वेषणे त्वरा देवतानां यथा वाच्यो न भवेयं तथा कुरु। अतः इदानीं मम एतद् वचनं शृणोतु। भवती भर्तुः अन्वेषणे त्वरा, त्वरते इति शब्दस्य शीघ्रं करोतु इति। त्वरते इत्युक्ते शीघ्रं करोति इत्युक्ते शीघ्रं तत्र शीघ्रं कार्यं करोति इत्युक्ते इदानीं झटित्येव भवती भर्तुः अन्वेषणकार्यं करोतु। देवतानां यथा वाच्यः न भवेयं तथा कुरु इत्युक्ते देवताः मम निन्दनं यथा न कुर्युः तथा भवती करोतु इति वदति। एतावदुक्त्वा मार्कण्डेयः वदति एवमुक्त्वा दुहितरं तथा वृद्धाश्च मन्त्रिणः व्याधिदेशानुयात्रञ्च गम्यताञ्चेत्यचोदयत्। एवमुक्त्वा दुहितरं, दुहितरम् इत्युक्ते पुत्रीम् एवम् उक्त्वा, दुहिता इत्युक्ते पुत्री इत्यर्थः। दुहितृ शब्दः अत्र ऋकारान्त पुंलिङ्ग क्षम्यताम् ऋकारान्त स्त्रीलिङ्गशब्दः।
दुहिता दुहितरौ दुहितरः दुहितरम् इति द्वितीया विभक्तौ एकवचनम्। पुत्रीम् इत्यर्थः। एवञ्च दुहितरम् एव मुक्त्वा पुत्रीम् एव मुक्त्वा तथा वृद्धांश्च मन्त्रिणः वृद्धान् मन्त्रिणः च एतदुक्त्वा व्याधिदेश अनुयात्रम् अनुयात्रं व्याधिदेश इत्युक्ते अनुयात्रं सः आदिष्टवान् अनुयात्रम् आदिष्टवान् इत्युक्ते अनुयात्रम् इति शब्दस्य गमनार्थम् अपेक्षिता सामग्री तत्र व्याख्याने तथैव उक्तमस्ति। इत्युक्ते किं तत्र यानं तथैव तेन सह अङ्गरक्षकाः अश्वाः यानम् इत्युक्ते तत्र अश्वाः एते अश्वाः अपि तत्र अन्तर्भवन्ति आहत्य प्रयाणार्थम् अपेक्षिता सर्वविधा अपि सामग्री तत्र अङ्गरक्षकान् अपि योजयित्वा एतत् सर्वमपि तत्र अनुयात्रम् इत्यस्य अर्थः। अनुयात्रं व्याधिदेश इत्युक्ते अनुयात्रायाः व्यवस्थां कल्पितवान् इति। इत्युक्ते प्रयाणसामग्र्याः व्यवस्थां कल्पितवान् इत्युक्ते प्रयाणसामग्र्याः व्यवस्थां भवन्तः कुर्वन्तु एतस्याः प्रयाणस्य व्यवस्थां भवन्तः कुर्वन्तु इति सः मन्त्रिणः आदिष्टवान्। तथा कृत्वा तत्र व्याधिदेश इति क्रियापदं तत्र आदिशति तत्र दिशति इति क्रियापदं मूलं क्रियापदं वि आङ् इति उपसर्गद्वयं तेन व्यादिशति इति भवति तस्य लिट्लकाररूपं व्याधिदेश इति आदिष्टवान् इत्यर्थः। तथा आदिश्य वदति गम्यताञ्चेत् यचोदयत् गम्यताम् इति अचोदयत् च अचोदयत् इत्युक्ते चोदितवान् इत्युक्ते प्रेरितवान्। अनन्तरं साभिवाद्य पितुः पादौ व्रीडितेव मनस्विनी पितुर्वचनमाज्ञाय निर्जगामा विचारितम्। सा पितुः पादौ अभिवाद्य व्रीडिता इव मनस्विनी मनस्विनी सा मनस्विनी इत्युक्ते उत्तमं मनः अस्याः अस्ति इति मनस्विनी शोभनं मनः प्रशस्तं मनः यस्याः अस्ति सा मनस्विनी इति। सा व्रीडिता इव व्रीडिता इत्युक्ते लज्जिता इति लज्जिता इव पितुः वचनम् आज्ञाय पितुः पित्रा उक्तं वाक्यम् आज्ञारूपेण स्वीकृत्य आज्ञाय इत्युक्ते अत्र आज्ञारूपेण स्वीकरोति इति आज्ञापयति इत्युक्ते आज्ञां ददाति इति आजानाति इत्युक्ते आज्ञां स्वीकरोति इति। तत्र आज्ञां ददाति इत्यस्मिन् अर्थे आज्ञापयति इति क्रियापदम् आज्ञां स्वीकरोति इत्यस्मिन् अर्थे संस्कृते आजानाति इति क्रियापदम्। अत्र आज्ञाय इति आज्ञां स्वीकृत्य इत्यर्थे। एवञ्च पितुः वचनम् आज्ञाय इत्युक्ते पितुः वचनम् आज्ञारूपेण स्वीकृत्य सा निर्जगाम अविचारितम् अविचारितं पुनः तत्र गन्तव्यं वा न वा इति विचारमपि अकृत्वा निर्जगाम निर्गतवती। गच्छति इति क्रियापदं मूलं क्रियापदं तस्य लिट्लकारे जगाम निर् इति उपसर्गः एवञ्च निर्जगाम इत्युक्ते ततः प्रस्थितवती इत्यर्थः। एवञ्च वरान्वेषणं कर्तुं सा स्वयं गच्छति इदानीं। सा हैमं रथमास्थाय स्थविरैः सचिवैर्वृता तपोवनानि रम्याणि राजर्षीणां जगामः। इदानीं सा राजर्षीणां तपोवनानि रम्याणि तपोवनानि जगाम गतवती। कथं हैमं रथम् आस्थाय आस्थाय इत्युक्ते अत्र आश्रित्य इत्युक्ते हैमे रथे उपविश्य हैमम् इत्युक्ते सुवर्णमयं
हेमः इति शब्दस्य सुवर्णम् इत्यर्थः। हेम्नः इदं हैमम् इति, अथवा हेम्नः विकारः हैमम् इत्युक्ते हेम्ना निर्मितम् इत्युक्ते सुवर्णेन निर्मितम्। एवञ्च हैमं रथम् आस्थाय स्थविरैः सचिवैः वृता। स्थविराः इत्युक्ते वृद्धाः, स्थविरैः वृद्धैः सचिवैः वृता आवृता इत्युक्ते तां परितः तया सह तत्र वृद्धाः सचिवाः अपि गतवन्तः। साह इमं रथमास्थाय स्थविरैः सचिवैर्वृता तपोवनानि रम्याणि राजर्षीणां जगामः। राजर्षीणां तपोवनानि सा जगाम। मान्यानां तत्र वृद्धानां कृत्वा पादाभिवादनं वनानि क्रमशस्तात सर्वाण्येवाभ्यगच्छत। मान्यानां वृद्धानां तत्र तस्मिन् तत्र तेषु तपोवनेषु वृद्धानां मान्यानां पादाभिवादनं कृत्वा ये माननीयाः वृद्धाः सन्ति तेषां पादाभिवादनं कृत्वा क्रमशः वनानि सर्वाणि अभ्यगच्छत। क्रमशः इत्युक्ते एकस्य अनन्तरम् एकम् इत्येवं रीत्या क्रमेण सर्वाण्यपि तपोवनानि सा अभ्यगच्छत, अभिगतवती इत्युक्ते तद्दिशि गतवती इत्यर्थः। तत्र अभिगच्छते इति क्रियापदम् अत्र प्रयुक्तं। वस्तुतः अभिगच्छति इति लोके तु अभिगच्छति इति परस्मैपदिप्रयोगः श्रूयते अधिकतया। अभिगच्छते इति सामान्यतः प्रयोगः न क्रियते लोके, अतः अत्र आर्षप्रयोगः इति अस्माभिः स्वीकरणीयं भवति। यतोहि अभ्यगच्छत इति अभिगच्छते इति आत्मनेपदिरूपस्य लङ्लकाररूपं भवति। लङ्लकारे पुरुषे एकवचनं भवतु, तत्र आर्षप्रयोगः भवति। एवञ्च सर्वाण्यपि तपोवनानि सा गतवती। एवं तीर्थेषु सर्वेषु धनोत्सर्गं नृपात्मजा कुर्वती द्विजमुख्यानां तं तं देशं जगामः। एवं सर्वेषु तीर्थेषु, तत्र तीर्थम् इति भवति, क्षेत्रम् इति भवति। तीर्थम् इत्युक्ते जलकारणेन यत्र तस्य स्थलस्य किमपि माहात्म्यमस्ति तत् स्थानं तीर्थम् इति उच्यते। क्षेत्रम् इत्युक्ते भूमिकारणेन, इत्युक्ते केनापि तत्र तपः आचरितम् इति वा केनापि कारणेन आहत्य तत्र भूमिकारणेन यस्य स्थलस्य माहात्म्यमस्ति तत् क्षेत्रम् इति। किन्तु जलकारणेन इत्युक्ते तत्र पवित्रं किमपि जलमस्ति। उदाहरणार्थं तत्र वाराणसी अस्ति, तत्र गङ्गानदी प्रवहति। गङ्गानद्याः कारणेन तस्य क्षेत्रस्य माहात्म्यम् इति चेत् तदा वाराणसी तीर्थं भवति। एवञ्च यत्र नदीकारणेन वा अथवा तत्र सरोवरः अथवा तटागः कश्चन एवम् आहत्य कोऽपि जलाशयः तत्र भवति, तस्य किमपि महत्त्वमस्ति, पवित्रं किमपि जलस्य स्थानमस्ति, तेन कारणेन तस्य प्रदेशस्य यदि माहात्म्यं तर्हि तत् तीर्थम् इति उच्यते। एवञ्च अत्र तीर्थशब्दस्य अत्र अयमर्थः। एवं सर्वेषु तीर्थेषु सा धनोत्सर्गं कृतवती। धनोत्सर्गः इत्युक्ते धनस्य वितरणम्। उत्सर्गः इति शब्दस्य तत्र त्यागः इत्यर्थः। सामान्यतः उत्सृजति इत्युक्ते त्यजति, उत्सर्गः इत्युक्ते त्यागः। किन्तु अत्र धनस्य उत्सर्गः इत्युक्ते धनत्यागः, तन्नाम धनस्य वितरणं, धनस्य दानं, धनदानं सर्वत्र कृतवती। एवञ्च धनोत्सर्गं कुर्वती द्विजमुख्यानां तं तं देशं जगाम। द्विजमुख्यानां धनोत्सर्गं कुर्वती इत्यपि भवितुमर्हति।
अथवा धनोत्सर्गं कुर्वती सा द्विजमुख्यानां तं तं देशं जगाम। इत्युक्ते यत्र द्विजमुख्याः वसन्ति इत्युक्ते तत्र ऋषयः तादृशाः यत्र यत्र वसन्ति तादृशान् देशान् सा गतवती। अथवा द्विजमुख्यानां कृते धनस्य वितरणं कृत्वा अथवा धनदानं कृत्वा धनदानं कुर्वती सा विभिन्नान् देशान् एवमर्थः स्वीकर्तुं शक्यते इति अत्र एषः अध्यायः समाप्यते। ततः परं चतुर्नवतितमः अध्यायः, चतुर्नवतितमः न, क्षम्यतां, चतुर्नवत्यधिकद्विशततमः अध्यायः। अत्र वनपर्वणि एव इदानीं 94,200 अध्यायाः समाप्ताः, न तु श्लोकाः, अध्यायाः। एकैकस्मिन् अध्याये इदानीं पश्यन्तु, अस्मिन् अध्याये 140 श्लोकाः। प्रायेण एवमेव संख्या भवति, कदाचित् तत्र 50 उपपञ्चाशाः श्लोकाः प्रायः प्रत्यध्यायं भवन्ति। इदानीम् अत्र अस्माभिः अग्रिमः अध्यायः पठनीयः। मार्कण्डेय उवाच तदा मया आरम्भे यत्र आरम्भः कृतः सः भागः अत्र। अथ मद्राधिपो राजा नारदेन समागतः उपविष्टः सभामध्ये कथायोगेन भारत। अथ एवं स्थिते कदाचित् मद्राधिपः राजा नारदेन समागतः। मद्राधिपः राजा इत्युक्ते अश्वपतिः नारदेन समागतः इत्युक्ते नारदेन सह तस्य समागमः जातः, तस्य मेलनं जातम्। उपविष्टः सभामध्ये कथायोगेन भारत। सभामध्ये कथायोगेन इत्युक्ते कथां कुर्वन्, कथा इत्युक्ते अत्र वार्तालापः, वार्तालापं कुर्वन् कथायोगे सभाविष्टः। एवं सम्भाषणं कुर्वन् तत्र सभामध्ये नारदः अश्वपतिश्च आस्ताम्। ततोऽभिगम्य तीर्थानि सर्वाण्येवाश्रमांस्तथा आजगाम पितुर्वेश्मा सावित्री सह मन्त्रिभिः। ततः तीर्थानि अभिगम्य सर्वाणि तीर्थानि अभिगम्य इत्युक्ते सर्वेषामपि तीर्थानां सन्दर्शनं कृत्वा तथा आश्रमान् सर्वानपि आश्रमान् सन्दृश्य सर्वेषामपि आश्रमाणां सन्दर्शनं कृत्वा सावित्री मन्त्रिभिः सह पितुः वेश्म आजगाम। आजगाम इत्युक्ते आगतवती। केचन म्यूट् न कृतवन्तः इति मन्ये, कदाचित् तत्र शब्दः श्रूयते, कृपया तत्र सर्वे म्यूट् कुर्वन्ति चेत् सम्यक् भवति। आजगाम इति शब्दस्य अत्र आगतवती इति अर्थः। आगच्छति इत्यस्य लिट्लकाररूपमेतत्। वेश्म इति शब्दस्य गृहम् इत्यर्थः। वेश्म, वेश्मनी, वेश्मानि इति वेश्मन् इति नकारान्त नपुंसकलिङ्गशब्दः एषः। पितुः वेश्म आजगाम मन्त्रिभिः सह। नारदेन सहासीनं सा दृष्ट्वा पितरं शुभा उभयोरेव शिरसा चक्रे पादाभिवादनम्। एवञ्च तत्र यदा सावित्री आगतवती महान् शब्दः तत्र यदि कोऽपि म्यूट् न कृतवान् तर्हि कृपया म्यूट् करोतु।
महोदय आम् आमाम् न तत्र केनापि म्यूट् न कृतम् इति भाति तत्र मध्ये महान् शब्दः श्रूयते अतः यदि केनापि म्यूट् न कृतं चेत् तत्र म्यूट् करोतु एवञ्च नारदेन सह आसीनं पितरं दृष्ट्वा नारदेन सह पिता उपविष्टः आसीत् अश्वपतिः उपविष्टः आसीत् तं दृष्ट्वा सा शुभा शुभा इति तस्याः विशेषणं मङ्गलकरी इत्यर्थः एतादृशानि विशेषणानि तत्र बहूनि प्रयुज्यन्ते तादृशी सा उभयोरेव शिरसा चक्रे पादाभिवादनम् उभयोरपि नारदस्य तथैव पितुः अश्वपतेश्च द्वयोरपि शिरसा पादाभिवादनं चक्रे शिरसा सा अभिवादनं कृतवती द्वयोरपि पादयोः अग्रे नारदः उवाच स्वगता भूत् सुतेयं ते कुतश्चैवागता नृप किमर्थं युवतीं भर्त्रे न चैनां सम्प्रयच्छसि नारदः पृच्छति तं तत्र सावित्रीं यदा पश्यति तदानीं नारदः अश्वपतिं पृच्छति स्वगताभूत् सुतेयं ते ते इयं सुता तव इयं सुता क्व गता अभूत् कुत्र गतवती आसीत् कुतश्चैव आगता नृप कुतः इदानीम् आगतवती किमर्थं युवतीं भर्त्रे न चैनां सम्प्रयच्छसि येनां युवतीं भर्त्रे किमर्थं न सम्प्रयच्छसि इत्युक्ते एतस्याः विवाहं किमर्थं त्वं न करोषि इति नारदः पृच्छति तदा अश्वपतिः उवाच कार्येण खल्वनेनैव प्रेषिताद्यैव चागता एतस्याः शृणु देवर्षे भर्तारं योनया वृतः वस्तुतः तस्मै कार्याय एव एषा प्रेषिता आसीत् मया योग्यं वरम् अन्विष्य आगच्छतु योग्यं वरं चित्वा आगच्छतु इति तत्कार्यार्थमेव एषा मया प्रेषिता एवम् उक्त्वा एव एषा मया प्रेषिता इदानीमेव अद्यैव सा आगता इदानीमेव सा आगच्छन्ती अस्ति अतः इदानीं कोऽपि लब्धो वा कम् एषा वृतवती अथवा कम् एषा चितवती इति एतस्याः एव वचनं वयं शृणुमः एतस्या शृणु देवर्षे भर्तारं यो अनया वृतः यः अनया वृतः तस्य भर्तुः विषये तादृशं भर्तारम् एतस्याः भर्तारं शृणोतु वयं शृणुमः इति तात्पर्यम् एतस्याः मुखादेव वयं शृणुमः इदानीम् इति मार्कण्डेय उवाच सा ब्रूहि विस्तरेणेति पित्रा सञ्चोदिता शुभा तदैव तस्य वचनं प्रतिगृह्येदमब्रवीत् सा ब्रूहि विस्तरेण इति पित्रा सञ्चोदिता सा शुभा विस्तरेण ब्रूहि इति पित्रा सञ्चोदिता पित्रा प्रेरिता विस्तरेण ब्रूहि इति पित्रा सा उक्ता पित्रा सा प्रेरिता इति तदैव तस्य वचनं प्रतिगृह्य इदमब्रवीत् तदा एव तस्य वचनं प्रतिगृह्य तस्य इत्युक्ते पितुः वचनं प्रतिगृह्य पितुः वचनम् आज्ञारूपेण स्वीकृत्य सा इदम् अब्रवीत् इदं वचनम् अब्रवीत् एतद्वचनं सा उक्तवती आसीत् साल्वेषु धर्मात्मा क्षत्रियः पृथिवीपतिः द्युमत्सेन इति ख्यातः पश्चाच्चान्धो बभूवः द्युमत्सेनः इति कश्चित् क्षत्रियः पृथिवीपतिः इत्युक्ते राजा आसीत् कुत्र साल्वेषु साल्वः इत्यपि मद्रदेशस्य पार्श्वे विद्यमानं राज्यं तत् तत्र किञ्चित् पूर्वभागे मद्रदेशात् किञ्चित् पूर्वभागे इत्युक्ते इदानीं
इदानीन्तन तत्र भौगोलिकीं स्थितिम् अवलम्ब्य वक्तव्यं चेत् भारतस्य पञ्जाब् यदस्ति मद्रदेशः इदानीं पाकिस्ताने पञ्जाब् प्राविन्स् इति यदस्ति सः भागः तेन सह सङ्गतः भागः इत्युक्ते तत्र पञ्जाब् इदानीं भारते पञ्जाब् राज्यं यदस्ति तस्य राज्यस्य कश्चन भागः साल्वः इति तत्र महाभारते तत्र भीष्मेण अम्बा अम्बा इत्युक्ते भीष्मस्य अम्बा न अम्बा इति तत्र या कन्या आनीता स्वस्य भ्रातुः कृते सा अपि वस्तुतः साल्वदेशस्य राजानम् इष्टवती आसीत् इति तां कथां वयं जानीमः तत् साल्वराज्यम् इत्युक्ते तदेव अतः वस्तुतः मद्रदेशस्य प्रतिवेशिराज्यमित्येव वक्तुं शक्यते मद्रदेशेन सङ्गतं राज्यमित्येव वक्तुं शक्यते तस्य राज्यस्य राजा द्युमत्सेनः इति धर्मात्मा द्युमत्सेनः इति ख्यातः पश्चाच्च अन्धः बभूव सः कालक्रमेण अन्धः जातः नेत्रहीनः जातः विनष्टचक्षुषस्तस्य बालपुत्रस्य धीमतः सामीप्येन हृतं राज्यं छिद्रेऽस्मिन् पूर्ववैरिणा विनष्टचक्षुषः तस्य बालपुत्रस्य धीमतः अत्र विनष्टचक्षुः इति तस्य विशेषणं बालपुत्रः इत्यपि तस्य विशेषणम् अत्र विनष्टचक्षुः इति किमर्थं विनष्टं चक्षुः यस्य सः विनष्टचक्षुः कः द्युमत्सेनः तथैव बालपुत्रः बालपुत्रः अपि द्युमत्सेनः बालपुत्रः इत्यस्य अर्थः यस्य पुत्रः इतोपि बालः सः बालपुत्रः इत्युक्ते बालः पुत्रः यस्य सः बालपुत्रः इत्युक्ते तस्य पुत्रः इतोपि बालः आसीत् धीमतः तस्य धीमान् धीमन्तौ धीमन्तः इति धीमत् शब्दः तस्य धीमतः सामीप्येन हृतं राज्यं छिद्रे अस्मिन् पूर्ववैरिणा अस्मिन् छिद्रे इत्युक्ते एषः यदा छिद्रः जातः एतस्य यदा एवम् आपत् सञ्जाता तदानीं पूर्ववैरिणा तस्य पूर्ववैरी यः आसीत् तेन एतस्य राज्यं हृतम् एकक्षणम् अहं यत् नूतनमस्ति तद् उद्घाटयामि इदानीम् तस्य पूर्ववैरी कः इति अत्र नोक्तं पश्यामः अग्रिमश्लोकेन उक्तं वा इति इत्युक्ते यदा सः दुर्बलः सञ्जातः इत्युक्ते यदा सः नेत्रहीनः सञ्जातः यदा सः दुर्बलः सञ्जातः तदा अयमेव समीचीनः अवसरः इति मत्वा तस्य शत्रुः प्रतिवेशी यः आसीत् सः एतेन सह युद्धं कृत्वा एतस्य राज्यं हृतवान् अतः इदानीं तस्य राज्यमपि नास्ति तस्य पुत्रः इतोपि बालः तदा सबालवत्सया सार्धं भार्यया प्रस्थितो वनम् एवञ्च सः बालवत्सया भार्यया सार्धम् अत्र पश्यन्तु बालवत्सा इत्यपि भार्यायाः तस्य भार्यायाः विशेषणम् इत्युक्ते द्युमत्सेनः राजा यः आसीत् तस्य भार्या बालवत्सा अत्रापि पुनः बालवत्सा इति शब्दस्य अर्थः यस्याः वत्सः बालः अस्ति सा बालवत्सा एवञ्च सबालवत्सया सार्धं भार्यया प्रस्थितो वनं सः द्युमत्सेनः बालवत्सया भार्यया सार्धं वनं प्रस्थितः महारण्यं गतश्चापि तपस्तेपे
महाव्रतः महारण्यं गतश्चापि सः महाव्रतः तपः तेपे तपः तप्तवान् तेपे इति तपते इत्यस्य लिट्लकाररूपमेतत् तपते तपेते तपन्ते इति लट्लकाररूपाणि एतानि अत्र तेपे इति लिट्लकारे तेपे तेपाते तेपिरे इति एवं रूपाणि भवन्ति एवञ्च महारण्यं प्रविश्य महाव्रतः सः तपः तेपे तपः तप्तवान् तपः आचरितवान् तस्य पुत्रः पुरे जातः समृद्धश्च तपोवने सत्यवान् अनुरूपो मे भर्तेति मनसा वृतः तस्य पुत्रः पुरे जातः इत्युक्ते यदा पुत्रः जातः तदा तु तेषां राज्यमासीत् अतः नगरे एव पुरे नगरे एव जातः पुत्रः तत्र समृद्धस्य तपोवने इदानीं मातापितृभ्यां सह तपोवने अस्ति इति कारणेन तपोवने समृद्धः एवञ्च जातः नगरे किन्तु तपोवने समृद्धः तादृशः सत्यवान् अनुरूपो मे भर्ते इति मनसा वृतः तस्य नाम सत्यवान् इति मम अनुरूपः भर्ता इति मया सह मनसा वृतः मनसा अहं तं वृतवती अस्मि मनसा अहं तमेव अङ्गीकृतवती अस्मि इति पितरं वदति अत्र एतावत्पर्यन्तम् अद्य पर्याप्तमिति मन्ये अत्र प्रश्नाः सन्ति चेत् पृच्छन्तु अग्रे कञ्चन विषयं तत्र नारदः वदति तस्याः सत्यवतः विषये एकं विशिष्टं विषयं नारदः वदति इदानीं तत् प्रकरणम् अग्रे भविष्यति अत्र वयं एतावत्पर्यन्तम् अद्य पठामः तर्हि अत्र सन्देहाः प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु Okay, anyone has any questions, please ask. नमस्ते महोदय नमस्ते आं नमस्ते श्रूयते मम एकः प्रश्नः अस्ति ऋकारान्तपदानां विषये का वदति अहं विजया अस्मि अस्तु उच्यताम् अत्र ऋकारान्तपदानि पिता इति स्वीकुर्मः चेत् द्विवचने पितरम् इति ह्रस्वः भवति परन्तु भर्ता इत्यत्र दीर्घः भवति भर्तारं सत्यम् आमामां तथा एव माता अपि च स्वसा इति स्वीकुर्मश्चेत् स्वसारम् इति भवति किमपि पाणिनेयसूत्रम् इति मन्ये परन्तु कुत्र तत्र सामान्यतः सर्वत्रापि दीर्घः एव इदानीं यत्किमपि ऋकारान्तं पदं प्राप्तं चेत् तत्र अस्माभिः तत्र अधिकतया सामान्यतः सर्वत्रापि दीर्घः एव भवति केषुचित् विशिष्टशब्देषु वयं तत्र एतानि एव पदानि इति वक्तुं शक्नुमः तेष्वेव पदेषु ह्रस्वः भवति तानि पदानि कानि इत्यपि इदानीं वदामि तदानीम् अवगन्तुं स्पष्टं भवति एकं पदं पिता इत्येव पिता पितरौ पितरः तथैव मातृशब्दः अपि तथा भ्रातृशब्दः अपि तथा जामातृशब्दः अपि तथा तथैव दुहितृशब्दः अत्रैव आगतः दुहितृशब्दः सोऽपि तथा ननान्दा इति शब्दः अस्ति ननान्द्रशब्दः ननान्दा ननान्दरौ ननान्दरः इति ननान्दा इत्युक्ते पत्युः सहोदरी इत्यर्थः पत्युः इत्युक्ते भर्तुः अग्रजा अथवा अनुजा ननान्दा इति स्त्रीलिङ्गशब्दः ननान्दा ननान्दरौ ननान्दरः तत्र ननान्दारौ इति नास्ति अतः सोऽपि एकः तथैव याता इति शब्दः अस्ति याता यातरौ यातरः
तत्र याता इति यः याति सः याता इति तत्तु पुल्लिङ्गे तत्र तु याता यातारौ यातारः इत्येव यथा तृच् प्रत्ययान्ताः अन्ये शब्दाः यथा सन्ति तथा श्रोता श्रोतारौ श्रोतारः द्रष्टा द्रष्टारौ द्रष्टारः इति यथा तथा याता यातारौ यातारः इति कस्मिन् अर्थे याता इति गच्छति इति यः गच्छति अथवा यः याति सः याता तत्रापि ऋकारान्तः यातृशब्दः एव किन्तु अन्यः कश्चन स्त्रीलिङ्गे यातृशब्दः अस्ति तत्र यातृशब्द याता इत्यस्य अर्थः भवति सहोदरयोः पत्न्यौ इत्युक्ते इदानीं भवत्याः पत्युः अग्रजः अथवा अनुजः यः अस्ति तस्य पत्नी भवत्याः याता भवति एवमेव भवती तस्याः याता भवति इत्युक्ते तत्र किमपि पुराणप्रसिद्धं वक्तव्यं चेत् सीतायाः याता भवति ऊर्मिला तत्र तु सीतायाः साक्षात् सहोदरी एव स्यात् किन्तु यदि तत्र पत्युः द्वारा वक्तव्यं चेत् तथा इत्युक्ते सीतायाः याता ऊर्मिला इत्येवं रीत्या तत्रापि यातृशब्दः यः भवति ऋकारान्तशब्दः तत्रापि यातरौ इति ह्रस्वः एव याता यातरौ यातरः इति एतावन्तः शब्दाः एतावत्सु शब्देषु ह्रस्वः भवति अन्येषु शब्देषु सर्वत्रापि दीर्घः एव भवति अस्तु महोदय बहु धन्यवादः बहुदिनेभ्यः एषः सन्देशः आसीत् मम मनसि धन्यवादः अस्तु Anyone else have any other questions? ऋकारन्त शब्द like br barane bharta this duhitr शब्द दुः धातोः कुछ संबंधः अस्ति वा का वदति इदानीं बृ भरणे धातु भर्ता भवत्याः नाम किं भवति जयश्री दुहितृ शब्द दुः धातु किमपि सम्बन्धम् अस्ति वा तथा सम्बन्धः अस्ति वा इति न जानामि अहं बिकास् ऋकारान्त शब्द डिस्कशन् न सामान्यतः तत्र ऋकारान्तशब्दाः अस्माभिः ये शब्दाः विशेषरूपेण श्रूयन्ते ते सर्वेपि तृच् प्रत्ययान्ताः इत्युक्ते कर्ता इत्यस्मिन् अर्थे तृच् इति प्रत्ययः भवति तं तृच् प्रत्ययं योजयामः चेत् सर्वत्रापि एवं श्रोता द्रष्टा वक्ता इत्येवं नेता इत्येवं शब्दाः भवन्ति ऋकारान्तः एते अत्र सर्वत्रापि धातुना सम्बन्धः भवत्येव किन्तु इदानीं पिता माता इत्येतेषु धातुमूलत्वं दर्शयितुं शक्यते यः पाति सः पिता इति इत्युक्ते पा धातोः तत्र सम्बन्धः स्यात् किन्तु अत्र पिता इति शब्दः माता इति शब्दः एते सर्वे शब्दाः अव्युत्पन्नाः शब्दाः इति स्वीक्रियन्ते अव्युत्पन्नाः शब्दाः व्युत्पत्ति नास्ति इत्युक्ते तत्र कस्माचित् धातोः कञ्चित् प्रत्ययं योजयित्वा निष्पादितं पदम् इति न किन्तु केचन तु किं कुर्वन् चिन्तयन्ति यः कोऽपि शब्दः संस्कृते भवतु तस्य कश्चन धातुः अस्ति मूलभूतः कश्चन धातुः अस्ति तस्मात् धातोः एषः शब्दः निष्पन्नः इति दर्शनीयम् इति तत्र केचन तथा व्युत्पत्तिं दर्शयन्ति तथा दर्शयितुं ते उणादिप्रत्ययानां साहाय्यं स्वीकुर्वन्ति
तत्र उणादिप्रत्ययाः इति बहवः सन्ति, तान् प्रत्ययान् योजयित्वा तथा निष्पादयन्ति। सः कश्चन क्रमः अस्ति, किन्तु तस्य आवश्यकता नास्ति वस्तुतः। अतः तत्र दुहितृशब्दोऽपि तादृशः कदाचित् भवितुम् अर्हति, किन्तु तथा सम्बन्धं दर्शयामः चेदपि वयं तत्र किमपि औचित्यं न पश्यामः। इत्युक्ते दोहनक्रिया इत्यस्ति, दुहधातोः दोहनक्रियार्थः, तस्याः क्रियायाः पुनः पुत्र्याश्च सम्बन्धः कथञ्चित् बलात् कल्पनीयः तावदेव। तेन कारणेन तत्र धातुमूलत्वं किमपि वक्तव्यं नास्ति तत्र। अस्तु, धन्यवादः महोदय। Anyone else? Okay, I think that is it, Mahodaya. राम महोदयः नास्ति वा? नास्ति, अद्य सः न आगच्छति। कन्नन् महोदय अपि न आगतवान्। कण्णन् महोदय, तस्य स्कैप् लागिन् नास्ति। ओ अस्तु। अस्तु महोदय। अस्तु, तर्हि अन्ये केऽपि प्रश्नाः न सन्ति चेत् समापयामः। शान्तिमन्त्रम् उक्त्वा समापयामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। धन्यवादः महोदय। नमस्कारः। नमस्कारः, शुभरात्रिः सर्वेभ्यः। शुभरात्रि। धन्यवादः।